श्री गणेशाय नमः। श्री हनुमदष्टोत्तर शतनाम स्तोत्र। ओम हनुमानंजना सूनुर धीमान केसरी नंदनः। वातात्मजो वरगुणो वानरेन्द्रो विरोचनः। सुग्रीव सचिवः श्रीमान् सूर्य शिष्य सुखप्रदः। ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः। जितेन्द्रियो जिताराति रामदूतो रणोत्कटः। संजीविनी समाहर्ता सर्वसैन्य प्रहर्षकः। रावणाकंप्य सौमित्री नयन स्फुट भक्तिमान। अशोक वनिकाच्छेदी सीता वात्सल्य भाजनम। विषेदद भूमितनयार पितरामांगुलीयकः। चूडामणि समानेता राम दुःखापहारकः। अक्ष्यहंता वीक्ष्यतारिस् तृणीकृत दशाननः। कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः। सुरसा विजयोपाय वेत्तासुरनरार्चितः। जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः। जम्बुमाली रिपुर्जम्भ वैरिसाद्वसनाशनः। अस्त्रावद्यो राक्षसारी सेनापति विनाशनः। लंकापुर प्रदग्धा च वालानल सुशीतलः। वानर प्राण संदाता वाली सोनो प्रियंकरः। महारूपधरो मान्यो भीमो भीम पराक्रमः। भीमदर्पहरो भक्त वत्सलो भर्तिताशरः। रघुवंश प्रियकरो रणधीरो रयाकरः। भरतार्पित संदेशो भगवच्छिलष्ट विप्रग्रह। अर्जुन ध्वजवासी च तर्जिताशरनायकः। महान् महामधुरवाङ् महात्मा मातरिष्वजः। मरुन्नुतो महोदार गुणो मधुवन प्रियः। महाधैर्यो महवीर्यो मिहिराधिक कांतिमान। अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी। वशीकृताखिल जगत् वरदो वानराकृतिः। भिक्षुरूप प्रतिच्छन्नो भीतिदो भीतिवर्जितः। भूमिधर हरो भूति दायको भूत सन्नुतः। भुक्ति मुक्ति प्रदो भूमा भुज निर्जित राक्षसः। वाल्मीकि स्तुत माहात्म्यो विभीषण सुहृद विभुः। अनुकंपा निधि पंपा तीरचारे प्रतापवान। बहुमास्त्र हत रामादि जीवनो ब्रह्मवत्सलः। जय वार्ता हरो जेता जानकी शोकनाशनः। जानकी राम साहित्य कारी जन सुखप्रदः। बहुयोजन गंता च बलवीर्य गुणाधिकः। रावणालय मर्दी च राम पादाब्जवाहकः। राम नाम सलद्वक्तो रामायण कथाधृतः। रामस्वरूप विलसन मानसो रामवल्लभः। इत्थमष्टोत्तर शतं नाम्नां वातात्मजयस्य यः। अनुसन्ध्यं पठेतस्य मारुतिं सम्प्रसीदति। प्रसन्ने मारुतौ रामो भुक्ति मुक्ति प्रयच्छति। ओम हनुमानंजना सूनुर धीमान केसरी नंदनः। वातात्मजो वरगुणो वानरेन्द्रो विरोचनः। सुग्रीव सचिवः श्रीमान् सूर्य शिष्य सुखप्रदः। ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः। जितेन्द्रियो जिताराति
रामदूतो रणोत्कटः सञ्जीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषेदद भूमितनयार पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमाली रिपुर्जम्भ वैरिसाध्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महवीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिपम्पा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ता हरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामसलद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। ओम हनुमानंजना सोनुर धीमान् केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषेदद भूमितनयार पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः
कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमाली रिपुर्जम्भ वैरिसाद्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महवीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृद्विभुः अनुकम्पानिधि पंपा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ता हरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनाम सलद्वक्तो रामायण कथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति ओम हनुमानंजना सोनुर धीमान् केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्य सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषेददभूमितनयार पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमाली रिपुर्जम्भ वैरिसाद्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः
वानरप्राणसन्दाता वालिसोनो प्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृद्विभुः अनुकम्पानिधि पंपा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामसलद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति ओम हनुमानंजना सूनुर धीमान केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्य सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषेदद भूमितनयार पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमाली रिपुरजम्भ वैरिसाध्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनो प्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ्
महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृद्विभुः अनुकम्पानिधिपम्पा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामसलद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति ओम हनुमानंजना सूनुर धीमान केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्य सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदद भूमितनयार पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमाली रिपुरजम्भ वैरिसाद्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापति विनाशनः लंकापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनो प्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा
भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृद्विभुः अनुकम्पानिधिपम्पा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ता हरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनाम सलद्वक्तो रामायण कथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। ओम हनुमानंजना सूनुर धीमान केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्य शिष्य सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्य प्रहर्षकः रावणाकंप्य सौमित्री नयन स्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्य भाजनम विषेदद भूमितनयार पितरामांगुलीयकः चूडामणि समानेता राम दुःखापहारकः अक्षहन्ता वीक्ष्यतारिस् तृणीकृत दशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमाली रिपुर्जम्भ वैरिसाध्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापति विनाशनः लंकापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनो प्रियंकरः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मी ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृद्विभुः अनुकम्पानिधिपम्पा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ता हरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः
रावणालयमर्दी च रामपादाब्जवाहकः रामनामसलद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः। इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेतस्य मारुतिं सम्प्रसीदति। प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। ओम हनुमानंजना सूनुर धीमान् केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्य सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषेदद्भूमितनयार् पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमाली रिपुर्जम्भ वैरिसाद्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महवीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिपम्पा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ता हरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामसलद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेतस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। ओम हनुमानंजना सूनुर
धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषेदद भूमितनयार पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमाली रिपुर्जम्भ वैरिसाध्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महवीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिपम्पा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ता हरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनाम सलद्वक्तो रामायण कथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। ओम हनुमानंजना सूनुर धीमान् केसरिनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री
नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषेदद भूमितनयार पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहतलक्ष्मणः जम्बुमाली रिपुर्जम्भ वैरिसाध्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापतिविनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनुप्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महवीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिपम्पा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामसलद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति ओम हनुमानंजना सोनुर धीमान् केसरीनन्दनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्यः सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषेदद भूमितनयार पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः
जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमाली रिपुर्जम्भ वैरिसाद्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापति विनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनो प्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणः सुहृद्विभुः अनुकम्पानिधि पंपा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामसलद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति ओम हनुमानंजना सूनुर धीमान केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्य सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनम् विषेदद भूमितनयार पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमाली रिपुर्जम्भ वैरिसाद्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापति विनाशनः लङ्कापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनो प्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त
वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिलजगत् वरदो वानराकृतिः भिक्षुरूपप्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधरहरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जितराक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषणसुहृद्विभुः अनुकम्पानिधिपम्पा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ताहरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जनसुखप्रदः बहुयोजनगन्ता च बलवीर्यगुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनामसलद्वक्तो रामायणकथाधृतः रामस्वरूपविलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। ओम हनुमानंजना सूनुर धीमान केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्यशिष्य सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्यप्रहर्षकः रावणाकम्प्य सौमित्री नयनस्फुट भक्तिमान् अशोकवनिकाच्छेदी सीतावात्सल्यभाजनं विषेदद भूमितनयार पितरामाङ्गुलीयकः चूडामणिसमानेता रामदुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस्तृणीकृतदशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमाली रिपुरजम्भ वैरिसाद्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापति विनाशनः लंकापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनो प्रियङ्करः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि
ज्ञानदो वत्सलो वशी वशीकृताखिल जगत् वरदो वानराकृतिः भिक्षुरूप प्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधर हरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जित राक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषण सुहृद्विभुः अनुकम्पानिधिपम्पा तीरचारे प्रतापवान् बहुमास्त्रहतरामादि जीवनो ब्रह्मवत्सलः जयवार्ता हरो जेता जानकी शोकनाशनः जानकी राम साहित्य कारी जन सुखप्रदः बहुयोजनगन्ता च बलवीर्य गुणाधिकः रावणालयमर्दी च रामपादाब्जवाहकः रामनाम सलद्वक्तो रामायण कथाधृतः रामस्वरूप विलसन् मानसो रामवल्लभः इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः अनुसन्ध्यं पठेत् तस्य मारुतिं सम्प्रसीदति प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति। ओम हनुमानंजना सूनुर धीमान केसरी नंदनः वातात्मजो वरगुणो वानरेन्द्रो विरोचनः सुग्रीव सचिवः श्रीमान् सूर्य शिष्य सुखप्रदः ब्रह्मदत्तवरो ब्रह्म भूतो ब्रह्मर्षि सन्नुतः जितेन्द्रियो जिताराति रामदूतो रणोत्कटः संजीविनी समाहर्ता सर्वसैन्य प्रहर्षकः रावणाकंप्य सौमित्री नयन स्फुट भक्तिमान् अशोक वनिकाच्छेदी सीता वात्सल्य भाजनम विषेदद भूमितनयार पितरामांगुलीयकः चूडामणि समानेता राम दुःखापहारकः अक्ष्यहन्ता वीक्ष्यतारिस् तृणीकृत दशाननः कुल्याकल्पमहाम्भोधि सिंहिका प्राणनाशनः सुरसा विजयोपाय वेत्तासुरनरार्चितः जाम्बवन्नुत्तमाहात्म्यो जीविताहत लक्ष्मणः जम्बुमाली रिपुर्जम्भ वैरिसाध्वसनाशनः अस्त्रावद्यो राक्षसारी सेनापति विनाशनः लंकापुरप्रदग्धा च वालानलसुशीतलः वानरप्राणसन्दाता वालिसोनो प्रियंकरः महारूपधरो मान्यो भीमो भीमपराक्रमः भीमदर्पहरो भक्त वत्सलो भर्तिताशरः रघुवंशप्रियकरो रणधीरो रयाकरः भरतार्पितसन्देशो भगवच्छिलष्टविप्रग्रह अर्जुनध्वजवासी च तर्जिताशरनायकः महान् महामधुरवाङ् महात्मा मातरिष्वजः मरुन्नुतो महोदार गुणो मधुवनप्रियः महाधैर्यो महावीर्यो मिहिराधिककान्तिमान् अन्नदो वसुदो वाग्मि ज्ञानदो वत्सलो वशी वशीकृताखिल जगत् वरदो वानराकृतिः भिक्षुरूप प्रतिच्छन्नो भीतिदो भीतिवर्जितः भूमिधर हरो भूति दायको भूतसन्नुतः भुक्तिमुक्तिप्रदो भूमा भुजनिर्जित राक्षसः वाल्मीकिस्तुतमाहात्म्यो विभीषण सुहृद्विभुः अनुकम्पानिधिपम्पा तीरचारे प्रतापवान्
बहुमास्त्र हतरामादि जीवनो ब्रह्मवत्सलः। जय वार्ता हरो जेता जानकी शोकनाशनः। जानकी राम साहित्य कारी जन सुखप्रदः। बहुयोजन गन्ता च बलवीर्य गुणाधिकः। रावणालयमर्दी च रामपादाब्जवाहकः। रामनाम सलद्वक्तो रामायण कथाधृतः। रामस्वरूप विलसन् मानसो रामवल्लभः। इत्थमष्टोत्तरशतं नाम्नां वातात्मजयस्य यः। अनुसन्ध्यं पठेतस्य मारुतिं सम्प्रसीदति। प्रसन्ने मारुतौ रामो भुक्तिमुक्ति प्रयच्छति।